श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सन्तः श्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्ती भुवनत्राणपदपङ्कजरे नमः। वरदाय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुभग्न्यमशेषतः पृथिव्यां प्रतितो राघवपादुका प्रभावः। निर्याधना पद्धति अभिषेकोत्सवात् तस्मात् यस्या निर्यादनोत्सवः अत्यरिच्यतां वन्दे भव्यां वरददेवताम्। अभिषेकोत्सवात् तस्मात् यस्या निर्यादनोत्सवः अत्यरिच्यतां वन्दे भव्यां वरददेवताम्। उपास्य वर्षाणि चतुर्दश त्वाम् उत्तारिकामुत्तरकोसलस्थाः सनन्तनाद्यैरपि दुर्विगाहं सान्तानिकं लोकम् अवापुरग्र्यं। पादावनी प्रत्ययितो हनुमान् सीतामिव त्वां चिरविप्रयुक्तां प्रणम्य पौलस्त्य रिपोरुदन्दं विज्ञापयामास विनीतवेषः। तवाभिषेकान् मणिपादरक्षे मूले निषेकादिव वृद्धियोग्यात् जहुस्तदैव दशाङ्गनानां प्रम्लानतां पत्रलताङ्गुराणि सर्वतस्त्वदभिषेकवासरे सम्यक् उद्धृतसमस्तकण्टके। राघवस्य विपिनेषु पादुके यत्र कामगमता व्यवस्थिता किं चतुर्दशभिरेव वत्सरैः नित्यमेव मणिपादुके युवां। पादयोस्त्रिभुवनादिराजयोः युवराज्यमधिगच्छद स्वयं। रामस्य राक्षसवधत्वरितस्य काले पादावनी प्रकटयन्निव पाष्णिगुप्तिम्। आचित्रकूटमधिगम्य शशंस वार्ताम् अव्याहतत्वदभिषेकमृदङ्गनादः। भद्राणि देवि जगतां प्रतिपादयिष्यन् प्रागेव येन भवतीं वरदोऽभ्यषिञ्चत्। मन्ये कपीश्वर विभीषणयोर्यथावत् सन्तन्यते स्म तथैव किलाभिषेकः। सम्पीड्यमान तमसा सरयूपनीतैः संवर्धितस्तव शुभैरभिषेकतोयैः। मन्ये बभूव जलधिर्मणिपादरक्षे रामस्त्रपावकशिखाभिरशोषणीयः। पादावनी त्वदभिषेचनमङ्गलार्थं भेरीशतं वृषमदाट्यत यत्प्रतीतैः। आकर्ण्यतस्य सहसा तुमुलं निनादं लङ्काकवाटनयनानि निमीलितानि। तापोद्गमस्त्वदभिषेकजलप्रवाहैः उत्सारितस्त्वरितमुत्तरकोसलेभ्यः। लेभे चिराय रघुपुङ्गवपादरक्षे लङ्कावरोधसुदृशां हृदयेषु वासम्। आवर्जितं विधिविधा मणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन। आसीन्निधानमभिषेकजलं त्वदीयं नक्तञ्चरप्रणयिनी नयनोदकानां। देवि त्वया स्नपनसम्पदि संश्रितायां दत्ते पुरे दशमुखस्य वलीमुखेन। आसीत्ततः प्रभृतिविश्वजनप्रतीतम् अभ्योऽग्निरितिः अविततं वचनं मुनीनाम्। आयोध्यकैस्त्वदभिषेकसमिद्धहर्षैः आत्मापिताः श्रुतिसुखं ननुते तदानीं। रामस्य राक्षसशिरोलभनेऽप्यशाम्यन् येषां ध्वनिर्विजयशङ्करवो बभूव। प्रथयितुमभिषेकं पादुके तावकीनं
दुरितशमनदक्षे दुन्दुभौ दाट्यमाने सपति परिगृहीतं साध्वसं देवि नूनं दशवदनवधूनां दक्षिणैर्नेत्रकोशैः रघुपतिपदरक्षे रत्नपीडे यदा त्वाम् अखिलभुवनमान्याम् अभ्यषिञ्चत् वसिष्ठः दशमुखमहिषीभिर्देवि बाष्पायिताभिः स्तनयुगम् अभिषेक्तुं तक्षणात् अन्वमंस्ताः रामस्त्राणि निमित्तमात्रम् इहते लब्धाभिषेका स्वयं रक्षस्तत्क्षपयाञ्चकार भवति भद्रासनस्तायिनी यद्दोष्णम् अधिवेलदर्पदवधू ज्वालोष्मलानां तदा निष्पिष्टैः कलदौतशैलशिखरैः कर्पूरचूर्णायितं श्रुत्वैवं हनुमन्मुखात् रघुपतेः प्रत्यागतिं तक्षणात् आसीदत् भरदानुवर्तनवशात् आरूढकुम्भस्थलां कालो निद्रकदुष्णधानमदिरा माद्यद्विरेफध्वनि श्लाघाचाडुभिरस्तुतेव भवतीं शत्रुञ्जयकुञ्जरः प्रत्यागतस्य भवतीम् अवलोक्य भर्तुः पादारविन्दसविते भरदोपनीतां पूर्वाभिषेकविभवा अभ्युचितां सपर्यां मध्ये सताम् अकृतमैथिलराजकन्यां सम्प्रेक्ष्य मैथिलसुधा मणिपादरक्षे प्रत्युद्गतस्य भवतीं भरतस्य मौळौ निर्दिश्य सा निभृतम् अञ्जलिना पुरस्तात् तारादिकाः प्रियसखीः असिषत् प्रणन्तुं तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वं तेनैव कल्वभजतां मणिपादरक्षे रक्षप्लवङ्गमपति भवतीं स्वमूर्ध्ना निर्वृत्तराक्षसचमू मृगया विहारो रङ्गेश्वरः सकलु राघववंशगोप्ता वंशक्रमात् उपनतं पदमाददानो मान्यं पुनस्त्वयि पदं निदते स्वकीयं तद्दादृशोः चरणयोः प्रणिपत्य भर्तुः पौरास्त्वया विधृतयोः प्रतिपन्नसत्त्वाः प्राप्ताभिषेकविभवाम् अभिपादुके त्वाम् आनन्दबाष्पसलिलैः पुनरभ्यषिञ्चन् मातस्त्वयैव समये विषमे विसम्यक् राजन्वतीं वसुमतीम् अवलोक्य रामः सञ्जीवनाय भरतस्य समग्रभक्तेः सत्यप्रतीश्वरतयैव चकार राज्यम् पादावणी प्रतिगतस्य पुरीम् अयोध्यां पौलस्त्यहन्तुः अभिषेकजलार्द्रमूर्तेः अंसे यदार्कम् अधिवास्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा त्वयैव यासौ चतुर्दशसमाः पदिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या विन्यस्यतां रघुपतेर्भुजशैलशृङ्गे भूयोऽपि तेन सहितां भवती बभार निस्तीर्णदुःखजलधेरनघस्य देवी त्वत्सम्प्रयुक्तरघुनाथपदान्वयेन सद्यः सनन्तनमुखैरपि दुर्निरीक्षा साम्राज्यसम्पदपरा भरतस्य जज्ञे निर्गद्य देवि भरताञ्जलिपद्ममध्यात् भूयः समागतवती पुरुषोत्तमेन पद्मेव भद्रमखिलं मणिपादरक्षे प्रातुश्चकार भवती जगदां त्रयाणां
रघुपतिमधिरोप्य सोचिते रत्नपीडे प्रपुनमभजदास्त्वं पादुके पादपीडं तदपि बहुमदिस्ते तादृशी नित्यमासीत् क्वनु खलु महितानां कल्प्यते तारतम्यम् अनुवृत्तरामभावः शङ्गे निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः सचमत्कारं पदेन भजति त्वाम् अनुवृत्तरामभावः शङ्गे निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः सचमत्कारं पदेन भजति त्वाम् श्रीकाव्यसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे निध्यातना पद्धति अष्टमी वैतालिकपद्धतिः नमस्ते पादुके पुंसां संसारार्णवसेतवे यदारोहस्य वेदान्ता वन्ति वैतालिकाः स्वयं नमस्ते पादुके पुंसां संसारार्णवसेतवे यदारोहस्य वेदान्ता वन्ति वैतालिकाः स्वयम् उचितमुपचरिष्यन् रङ्गनाथप्रभाते विधिशिवशनगाद्यान् बाह्यकक्ष्यान् निरुद्धान् चरणकमलसेवा सौख्यसाम्राज्यभाजां प्रथमविहितभागां पादुकाम् आद्रियेताः पद्माजुष्टं भजतु शरणं पादुका लब्धवारा प्रत्यासन्नास्तव परिजनाः प्रातरास्थानयोग्याः अर्धोन्मेषात् अधिकसुभगाम् अर्धनिद्रानुषङ्गां नाभीपद्मे तव नयनयोर्नाद पश्यन्तु शोभाम् उपनमति मुहूर्तं शेषसिद्धान्तसिद्धं तदिह चरणरक्षा रङ्गनाथ त्वयैषा मृदुपदमधिरूढा मञ्जुभिः सिञ्चितैः स्वैः उपदिशतु जनानाम् उत्सवारम्भवार्तां रङ्गाधीशमरुद्गणस्य मकुटात् आम्नाय वृन्दस्य वा प्रत्यानीय समर्पिता विधिमुखैः वारक्रमादाकतैः वाहारोहणसम्पृतं श्रमवरं सम्यक् विनेतुं क्षमा लीलासञ्चरणप्रिया स्पृशतु ते पादाम्बुजं पादुका वृत्तं क्रमेण बहुधा नियुतं विधीनाम् अर्धं द्वितीयम् इदम् अङ्कुरितं तवानः लीलासखिभिरुपनीय निवेश्यमाना मङ्क्तुं प्रभो त्वरयते मणिपादुका त्वां दिव्याप्सरोभिः उपदर्शितदीपवर्गे रङ्गाधिराजसुभके रजनीमुखेऽस्मिन् संरक्षिणी चरणयोः सविलासवृत्तिः नीराजनासनमसौ नयतु स्वयं त्वाम् आसनादुचितम् आसनान्तरं रङ्गनाद इति गन्तुमीहसे सन्नदेन विधिना समर्पितां सप्रसादम् अधिरोह पादुकां परिजनवनिताभिः प्रेक्षितप्राञ्जलिस्त्वां प्रणमति मदनोऽयं देवशुद्धान्तदासः पणिपदि शयनीयं प्रापयित्री सलीलं पदकमलमियं ते पादुका पर्युपास्ताम् इति निगमवन्ति वचसा समये समये गृहीतसङ्केतः अभिसरति रङ्गनाथः प्रतिपदभोगाय पादुके भवतीम् इति निगमवन्ति वचसा समये समये गृहीतसङ्केतः अभिसरति रङ्गनाथः प्रतिपदभोगाय पादुके भवतीम् श्री सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य श्री नरसिंहस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे वैतालिकपद्धति नवमी शृङ्गारपद्धतिः शौरे शृङ्गारचेष्टानां प्रसूतिं पादुकां भजे यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः
शौर्ये शुद्धा शृङ्गारचेष्टानां प्रसूतिं पादुकां भजे यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादभिप्रभुः प्रणददशेन्द्रमौलिमाला मकरन्तार्तरपरागपङ्किलेन अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः अवदात हिमां शुकानुशक्तं पदरक्षे त्वयि रङ्गिनः कदाचित् किमपि स्थितम् अद्वितीयमाल्यं विरलावस्थितमौक्तिकं स्मरामि असगायगृहीतरङ्गनाथाम् अवरोधाङ्गनसीम्नि पादुके त्वां सुदृशः स्वयम् अर्चयन्ति दूरात् अवतंसोत्फलवासितैः रपाङ्गैः निर्विश्यमानमपि नूतनसन्निवेशं कैवल्यकल्पितविभूषणकायकान्तिं कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गारनित्यरसिकं मणिपादरक्षे निद्रायितस्य कमितुः मणिपादुके त्वं पर्यङ्किका परिसरं प्रतिबध्यमाना श्वासानिलप्रचलितेन भजस्य भीष्णं नाभिः सरोजरजसा नवमङ्गरागं शैतवति रजन्यां पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरं वर्तसे त्वं फणिपदि शयनीयात् उत्थितस्य प्रभाते प्रथमनयनपातं पावनं प्राप्तुकामा चरणकमलसङ्गात् रङ्गनाथस्य नित्यं निगमपरिमलं त्वं पादुके निर्वमन्ति नियतमतिशयाना वर्तसे सावरोधं हृदयमधिवसन्तीं मालिकां वैजयन्तीम् उपनिषदफलाभिर्नित्यमुत्तं सनीयं कमपि जलधि कन्या हस्तसंवाहनार्हां तव तु चरणरक्षे देवि लीलारविन्दं चरणसरसिजं तच्चारुचानूरहन्तुः अखिलान्तःपुरवारेषु अनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथो विहारविक्रान्तिसहचरीं भवति अखिलान्तपुरवारेषु अनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथो विहारविक्रान्तिसहचरीं भवति। कवितार्घ्यसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यकृतिषु श्रीरङ्गनाथपादुकासहस्रे शृङ्गारबद्धतीर्दशमी अग्रदस्ते गमिष्यामि वृद्घन्ति कुशकण्टकान् इति सीतापि यद्वृत्तिम् ईयेष प्रणमामि ताम् अग्रदस्ते गमिष्यामि वृद्घन्ति कुशकण्टकान् इति सीतापि यद्वृत्तिम् ईयेष प्रणमामि ताम् शरदशतमम्बपादुके स्यां समयाहूत पितामहस्तुतानि मणिमण्डपिकासु रङ्गभर्तुः त्वदधीनानि गतागतानि पश्यन् त्वदीनपरिक्रमो मुकुन्दः तदधीनस्तव पादुके विहारः इतरपारतन्त्र्यमित्थम् इवयोः सिद्धमनन्यतन्त्रभूम्नोः रजसा तमसा च दुष्टसत्त्वे गहने चेतसि मामके मुकुन्दः उचितं मृगया विहारमिच्छन् भवतीम् आदृतपादुके पदाभ्यां क्षमया जगताम् अभित्रयाणाम् अवने देवि पदावनी त्वयैव अभिगम्यतमोऽपि संश्रितानाम् अभिगन्ता भवति स्वयं मुकुन्दः शिरसा भवतीं तदादि कश्चित् विधृतः कोऽपि पदस्पृशा भवत्या उभयोर्मधुवैरिपादरक्षे त्वदधीनां गतिमामनन्ति सन्तः स्पृशतः शिरसा पदेन च त्वां गतिमुत्तिश्य मुकुन्दपादुके द्वौ अवरोहति पश्चिमपदास्वात् अधिरोगत्यनगस्तदेव पूर्वः समयेषु अपदिश्य जैत्रयात्रां विविधान्तःपुरवाकुरा व्यतीतः
नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः जसंहननप्रसक्तलास्यं चरति त्वामधिरुह्य रङ्गनाथः पदरक्षिणि पावनत्वमास्तां रसिकास्वादमतः परं न विद्मः पदयोरनयो परस्य पुंसः तदनुग्राह्य विहारवत्तदेर्वा शिरसो मणिपादुके श्रुतीनां मनसो वा मम भूषणं त्वमेका कृपया मधुवैरिपादरक्षे कठिने चेतसि मामके विकर्तुं मकुटेषु दिवौकसां विदत्ते भवती रत्नविसंस्तुलेषु योग्यां शरणद्वयम् अर्भकस्य शौरेः शरदम्बोरुहचातुरीधुरीनं शकटासुरताटनेऽपि गुप्तं तव शक्त्या किल पादुके तदासीत् उत्तस्तुषो रङ्गशयस्य शेषात् आस्थानसिंहासनमारुरुक्षोः मध्ये निशान्तं मणिपादुके त्वां लीलापदन्याससखीं प्रपद्ये प्राप्त्याधिकाराः पदयः प्रजानाम् उत्तंसितामुत्तमपादुके त्वां रङ्गेशितुः स्वैरविहारकाले संयोजयन्त्यङ्घ्रि सरोजयुग्मे त्वयानुबद्धां मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः निशामयन्तो न पुनर्भजन्ते संसारकान्तारगतागतानि रूपान् अपूर्वरुचिरान् विहारान् पदक्रमेण प्रतिपद्यमाना बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीं पदेषु मन्देषु महस्वभित्वं निरन्त्रसंश्लेषवदी मुरारेः प्रत्यायनार्थं किल पादुके नः स्वाभाविकं दर्शयसि प्रभावम् कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगदो विभूत्यै अवैमि नित्यं मणिपादुके त्वाम् आकस्मिकीं रङ्गपदे प्रसक्तिम् उपागतानाम् उपदापशान्त्यै सुगावकाहां गतिमुद्वहन्तीं पश्यामि शौरेः पदवाहिनीं त्वां निम्नेषु तुङ्गेषु च निर्विशेषां सह प्रयाता सततं प्रयाणे प्राप्तासने संश्रितपादपीडा अलङ्घनीया सहजेन भूम्ना चायेव शौरेर्मणिपादुके त्वं पदस्पृशा रङ्गपदिर्भवत्या विचक्रमे विश्वमिदं क्षणेन तदस्य मन्ये मणिपादरक्षे त्वयैव विख्यातमुरुक्रमत्वं सञ्चारयन्ती पदमन्वदिष्टः सहायकृत्यं मणिपादरक्षे मातस्त्वमेका मनुवंशगोप्तुः गोपायतो गौतमधर्मधारान् त्वत्तस्त्रिविष्टपचरान् असपत्नयिष्यन् आरुह्यताक्ष्यम् अवरुह्य च दक्षिणेन शुद्धान्तभूमिषु पुनर्मणिपादरक्षे विश्राम्यति त्वयि विहारवशेन सौरिः विक्रम्य भूमिम् अखिलां बलिना प्रतिष्ठां देवे पदावनि दिवं परिमातु कामे आसीदतो दिनकरस्य करोपतापात् संरक्षितुं पदसरोजमुपर्यभूस्त्वं त्वत्सङ्गमाननुसहृत् विधिसम्प्रयुक्ता शुद्धिं पराम् अधिजगाम शिवत्वहेतुं रङ्गाधिराजपदरक्षिणि कीदृशी सा गङ्गा बभूव भवदीयगतागतेन वृद्धिं जग्गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः सञ्चारतस्तव तदा मणिपादरक्षे बृन्दावनं सपति नन्दनतुल्यमासीत् मातस्त्रयी मयतया चरणप्रमाणे
द्वे विक्रमेषु विविधेषु सहायभूते नादस्य साधु परिरक्षणकर्मणि त्वं दुष्टुद्विनाशनदशासु विहङ्गराजः पादावणि क्वचन विक्रमणे भुजानां पञ्चायुधीकररुहैर्भजते विकल्पं नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनम् अविकल्पसमाधियोग्या अक्षेद्रविद्भिः अधिगन्तुम् अशक्यवृत्तिः मातस्त्वया निरवधिर्निधिप्रमेयः प्रत्यान्तरेषु चरणावनिरङ्गशङ्की वात्सल्यनिघ्नमनसा जनसा कृतासौ सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वत्मना भगवतोऽपि गतिर्भवत्या ईष्टे पदावनि पुनः कैवेदरेषां व्यावर्तनस्य विषमात्तपदप्रचारात् रङ्गेश्वरेण सहलास्य विशेषबाजो लीलोचितेषु तव रत्नशिलाथलेषु मध्ये स्थितानि गदिचिन्मणिपादरक्षे सभ्यान् विशेषमयोक्तुमिति प्रतीमः नित्यं पदावनि निवेश्य पदं भवत्यां निष्पन्दकल्पपरिमेयपरिच्छदानि शृङ्गारशीतलतराणि भवन्ति काले रङ्गेश्वरस्य ललितानि गतागतानि भोगार्चनानि कृतिभिः परिकल्पितानि प्रीत्यैव रङ्गनृपतिः प्रतिपद्यमानः पश्यत्सु नित्यमितरेषु परिच्छदेषु प्रत्यासनं भजति काञ्चन पादुके त्वाम् अन्तस्तृतीयनयनैः स्वयमुत्तमाङ्गैः आविर्भविष्यत्यतिरिक्तमुखाम्बुजैर्वा न्यस्यन्तिरङ्गरसिकस्य विहारकाले वारक्रमेण कृतिनो मणिपादुके त्वां रङ्गेश्वरे समधिरूढविहङ्गराजे मातङ्गराजविधृतां मणिपादुके त्वाम् अन्वासते विधृतचारुशितातपत्राः स्वर्गौकसः सुभकचामरलोलहस्ताः विष्णोपदं गतिवशात् अपरित्यजन्तीं लोकेषु नित्यविषमेषु समप्रचाराम् अन्वेतुमर्हति त्रिधाम् अखिलैः सुरेन्द्रैः गङ्गा कथं नु गरुडध्वजपादुके त्वां भिक्षाम् अपेक्ष्य तनुजेन्द्रगृहं प्रयातुः गुप्त्यै गवां विहरतो वहतस्य दूत्यं तत्तादृशानि चरणावनिरङ्गभर्तुः त्वत्सङ्गमेन सुभगानि विचेष्टितानि निर्व्यज्यमाननवताललयप्रदिम्ना निर्यन्त्रणेन निजसञ्चरणक्रमेण मृद्नासिरङ्गनृपतेर्मणिपादुके त्वं दुःखात्मकान् प्रणमतां दुरितप्ररोहान् नित्यं ययेव जगतो मणिपादरक्षे सत्तास्थितिप्रयतनेषु परं निधानं सोऽवित्वदन्त्रचरितस्त्वदीनवृत्तिः का वा कदा तदितरेषु मितं पचेषु निर्विष्टनागशयनेन परेण पुंसा न्यस्ते पदे त्वयि पदावनि लोकहेतोः स्वर्गौकसां त्वदनुतावन तत्पराणां सद्यः पदानि विभताम् अबधं भवन्ति शरदुपगमकाले सन्त्यजन् योगनिद्रां शरणमुपगतानां त्राणहेतोः प्रयास्यन् जलति दुहितुरङ्गान् मन्दमादाय देवी त्वयि खलु निददाति स्वं पदं रङ्गनाथः स्पृशसि पदसरोजं पादुके निर्विघातं प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम् अपरमपि मुरारेः पूर्वम् आवीरकन्यासु अभिशरणविधीनां
अग्रिमा साक्षिणी त्वं प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् विविधवपुषि देवे विभ्रमद्यूतकाले अभिलषितसपत्नी गेहयात्रा विघातं लहयति रहसि त्वां षोडशस्त्रीसहस्रं तटभुवि यमुनाया सन्नवृत्तौ मुकुन्दे मुहुरधिगमहेतोः मुह्यतां यौवतानां शमयितुमलमासीत् शङ्खचक्रादिचिह्ना प्रतिपदविचिकित्सां पादुके बद्धदिस्ते अधिगतबहुशाखान् मञ्जुवाशशुकादीन् सरसिजनिलयायाः प्रीतये सङ्ग्रहीतुं प्रकटितगुणजालां पादुके रङ्गबन्धो उपनिषतटवीषु क्रीडितं त्वत्सनादं मुनिपरिषदि गीतं गौतमी रक्षणं ते मुहुरनुकलयन्तो मञ्जुवाशशकुन्ताः उषसि निजकुलाया दुत्तितादण्डकेषु स्वयमपि पदरक्षे स्वैरम् आम्रेडयन्ति यमनियमविशुद्धैः यं न पश्यन्ति चित्तैः श्रुतिषु चुलकमात्रं दृश्यते यस्य भूमा सुलभनिखिलभावं मांसदृष्टेर्जनस्य स्वयमुपहरसि त्वं पादुके तं पुमांसं निधिमिव निरपायं त्वाम् अनादृत्य मोहात् अहमिव मम दोषं भावयन् क्षुद्रमर्थं मयि सदि करुणायाः पूर्णपात्रे त्वया किं परमुपगमनीयः पादुके रङ्गनाथः कमपि कनकसिन्धोः सैकते सञ्चरन्तं कलशजलधिकन्या मेदिनी दत्तहस्तम् अनिशमनुभवेयं पादुके त्वय्यदीनं सुचरितपरिपाकं सूरिभिः सेवनीयं परिसरमुपयाता पादुके पश्यमादः करणविलयकेतात् कान्तिशीके विवेके पुरुषमुपनयन्ति पुण्डरीकाक्षमग्रे पुनरुदरनिवास क्लेशविच्छेदनं नः सा मे भूयात् सपदि भवति पादुके तापशान्त्यै यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः सौदामन्या सह कमलया सह्यजावृत्तिहेतुः काले काले चरति करुणा वर्षुग कृष्णमेघः सत्यालोकात् सकलमहितात् स्थानतो वा रघूनां शङ्गे मातः समधिकगुणं सैकतं सह्यजायाः पूर्वं चिरपरिचितं पादुके यत्यजन्त्या नीतो नाथस्तदितमितरन् नीयते न त्वयासौ अग्रे देवी त्वयि सुमनसाम् अग्रिमैरन्तरङ्गैः विन्यस्तायां विनयकरिमा वर्जितात् उत्तमाङ्गात् दत्ते पादं तरमुकुलितं त्वत्प्रभावादिशङ्गी देवः श्रीमान् तनुजमदनो जैत्रयात्रास्वनन्यः पौरोदन्तान् परिकलयितुं पादुके सञ्चरिष्णोः व्यक्ता वशिकविशिका वर्धनी रङ्गभर्तुः वेलातीतश्रुतिपरिमलैः व्यक्तिमप्येदि काल्ये विन्यासैस्ते विभुतपरिषन्मौलिविन्यासदृशैः आसंस्कारात् द्विजपरिषदा नित्य अभ्यस्यमाना श्रेयो हेतुः शिरसि जगतः स्थायिनी स्वेन भूम्ना रङ्गाधीशे स्वयमुदयिनी क्षेप्तुमन्दं तमिश्रं गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वं भवतीं परस्य पुरुषस्य रङ्गिनो महिमानमेव मणिपादुमन्महे
कथमन्यथा स्वमहिमप्रतिष्ठितः प्रतिष्ठति त्वयि पदात् पदं प्रभुः तिथिरष्टमी यदवतारवैभवात् प्रथमा तिथिस्त्रिजगताम् अजायत मणिपादुके त्वमुपनीय विदिकासु अदति करोषि तदनन्यचक्षुषाम् अपारप्रख्यातेः अशरणशरण्यत्वयसा ननु त्वं रङ्गेन्दोः चरणकमलस्याभिचरणं यया लभ्यः पङ्गप्रभृतिभिरसौ रङ्गनगर कृतोळीपर्यन्ते निधिरनकवाचां निरवधिः तत्तत्त्वासगृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणो वाल्लभ्यादविभक्तमन्त्रगतिस्त्वं मे गतिः पादुके लीलापङ्कजहल्लकोत्पलकलन् माद्रीगसेगोत्थिता यात्रामोदविकल्पना विवृणुते शुद्धान्तवारक्रमं सम्भवतु पादरक्षे सत्यसुपर्णादिरौपवाह्यगणः यात्रासु रङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति सम्भवतु पादरक्षे सत्यसुपर्णादिरौपवाह्यगणः यात्रासु रङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति। कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्य